ओम श्री गुरुवे नमः। श्री पंचमुखांजनेय स्तोत्रम्। जयेद्वानर नारसिंह खगराट क्रोडाश्व वक्रांचितम् पालाक्षस्फुट पंचवक्र रुचिरम् बालार्क कोटि द्युतिम् हस्ते स्थूल कपाल मुद्गर हलम् कौमोदकी दुर्वाहम् कट्वांगांकुशपाश पर्वतधरम् पीतांबरम् वानरम् पंचवक्त्रम् महाभीमम् त्रिपंचनयनैरुत्यम् नैर्युतम् दशभिर्बाहुभिर्युक्तम् सर्वकामार्थसिद्धिदम् कुर्वन्तु वानरम् वक्त्रम् कोटिसूर्यसमप्रभम् दंष्ट्राकरालवदनम् भ्रुकुटीकुटिलेक्षणाम् अस्तैव्य दक्षिणम् वक्त्रम् नारसिंहम् महाद्भुतम् अच्युग्रतेजो वपुषम् वपुषम् भीषणम् भयनाशनम् अच्युग्रतेजो वपुषम् भीषणम् भयनाशनम् पश्चिमम् गारुडम् वक्त्रम् वज्रद्रंष्टम् महाबलम् सर्वनागप्रशमनम् विषभूतादिकृन्तनम् उत्तरम् सौकरम् वक्त्रम् कृष्णम् दीप्तम् नभोज्वलम् पातालसिंहबेताल ज्वररोगादिनाशनम् ऊर्ध्वम् हयाननम् घोरम् दानवान्तकरम् परम् येन वक्त्रेण विप्रेन्द्रतारकाख्यम् महासुरम् जगानशरणम् तत्स्यात् सर्वशत्रुहरम् परम् ज्ञात्वा पञ्चमुखम् रुद्रम् हनुमन्तम् दयानिधिम् खड्गम् त्रिशूलम् कट्वांगम् पाशमङ्कुशपर्वतम् मुष्टिम् कौमोदकीम् वृक्षम् धारयन्तम् कमण्डलम् बिन्दिपालम् ज्ञानमुद्राम् दशभिर्मुनिपुङ्गवम् एतन्यायुधजालानि धारयन्तम् भजाम्यहम् प्रेतासनोपविष्टम् तम् सर्वाभरणभूषितम् दिव्यमालाम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् हनुमत् विश्वतोमुखम् पञ्चास्यमच्युतमनेकविचित्रवर्णम् वक्त्रम् शशाङ्कशिखरम् कपिराजवर्यम् पीतांबरादि मुकुटैरुपशोभिताङ्गम् लिङ्गाक्षमाध्यमनिशं मनसा स्मरामि मर्कटेशमहोत्साह सर्वशत्रुहरं परं शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर मां पश्य पश्य हनुमन् निजदृष्टिपातैः मां रक्ष रक्ष परितो रिपु दुःखपुञ्जात् पश्यां कुरु त्रिजगतीं वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च इति श्रीपञ्चमुख आञ्जनेयस्तोत्रम्। ओं श्रीगुरुवे नमः।